अथ 250 सर्गः। सा तु ताराधिपमुखी रावणेन निरीक्ष्यतम् गृध्रराजम् विनिहतम् विललापसु दुःखिता निमित्तम् लक्षणम् स्वप्नम् शकुनिस्वरदर्शनम् अवश्यम् सुखदुःखेषु नराणाम् परिदृश्यते न नूनम् राम जानासि महद्व्यसनमात्मनः धावन्ति नूनम् काकुत्स्थमदर्थम् मृगपक्षिणः अयम् हि कृपया राम माम् त्रातुमिह सङ्गतः शेते विनिहतो भूमौ ममाभाग्याद्विहङ्गमः त्राहि मामद्य काकुत्स्थलक्ष्मणेति वराङ्गना सुसन्द्रस्ता समाक्रन्दच्छृण्वताम् तु यथान्तिके ताम् क्लिष्टमाल्याभरणाम् विलपन्तीमनाथवत् अभ्यधावत वैदेहीम् रावणो राक्षसाधिपः ताम् लतामिव वेष्टन्तीमालिङ्गन्तीम् महाद्रुमान् मुञ्च मुञ्चेति बहुशः प्रापताम् राक्षसाधिपः रोषन्तीम् राम रामेति रामेण रहिताम् वने जीवितान्ताय केशेषु जग्राहान्तकसन्निभः प्रदर्शितायाम् वैदेह्याम् बभूव सचराचरम् जगत्सर्वममर्यादम् तमसान्धेन संवृतम् न वाति मारुतस्तत्र निष्प्रभो भूद्दिवाकरः दृष्ट्वा सीताम् परामृष्टाम् देवो दिव्येन चक्षुषा कृतम् कार्यमिति श्रीमान् व्याजहार पितामहः प्रहृष्टा व्यथिताश्चासन् सर्वे ते परमर्षयः दृष्ट्वा सीताम् परामृष्टाम् दण्डकारण्यवासिनः रावणस्य विनाशम् च प्राप्तम् बुद्ध्वा यदृच्छया स तु ताम् राम रामेति रुदतीम् लक्ष्मणेति च जगामादाय चाकाशम् रावणो राक्षसेश्वरः तप्ताभरणवर्णाङ्गी पीतकौशेयवासिनी राजराजपुत्री तु विद्युत्सौदामिनी यथा उद्धूतेन च वस्त्रेण तस्याः पीतेन रावणः अधिकम् परिबभ्राज गिरिर्दीप्त इवाग्निना तस्याः परमकल्याण्यास्ताम्राणि सुरभीणि च पद्मपत्राणि वैदेह्या अभ्यकीर्यन्त रावणम् तस्याः कौशेयमुद्धूतमाकाशे कनकप्रभम् बभौ चादित्यरागेण ताम्रमभ्रमिवातपे तस्यास्तद्विमलम् वक्त्रमाकाशे रावणाङ्कगम् नरराजविनारामम् विनालमिव पङ्कजम् बभूव जलदम् नीलम् भित्त्वा चन्द्र इवोदितः सुललाटम् सुकेशान्तम् पद्मगर्भाभमव्रणम् शुक्लैः सुविमलैर्दन्तैः प्रभावद्भिरलङ्कृतम् तस्याः सुनयनम् वक्त्रमाकाशे रावणाङ्कगम् रुजितम् व्यपमृष्टास्त्रम् चन्द्रवत्प्रियदर्शनम् सुनासम् चारुताम्रोष्ठमाकाशे हाटकप्रभम् राक्षसेन्द्रसमाधूतम् तस्यास्तद्वदनम् शुभम् शुशुभेन विना रामम् दिवा चन्द्र इवोदितः सा हेमवर्णा नीलाङ्गम् मैथिली राक्षसाधिपम् शुशुभे काञ्चनी काञ्ची नीलम् गजमिवाश्रिता सा पद्मपीता हेमाभा रावणम् जनकात्मजा विद्युद्घनमिवाविश्य शुशुभे तप्तभूषणा तस्या भूषणघोषेण वैदेह्या राक्षसेश्वरः बभूव विमलो नीलः सघोष इवतो यदः उत्तमाङ्गच्युता तस्याः पुष्पवृष्टिः समन्ततः सीतायाः ह्रियमाणायाः पपातधरणीतले सा तु रावणवेगेन पुष्पवृष्टिः समन्ततः समाधूता दशग्रीवम् पुनरेवाभ्यवर्तत अभ्यवर्तत पुष्पाणाम् धारावैश्रवणानुजम् नक्षत्रमाला विमला मेरुम् नगमिवोन्नतम् चरणान्नूपुरम् भ्रष्टम् वैदेह्या रत्नभूषितम् विद्युन्मण्डलसङ्काशम् पपातधरणीतले तरुप्रवालरक्ता सा नीलाङ्गम् राक्षसेश्वरम् प्रशोभयत वैदेही गजम् कक्ष्येव काञ्चनी
ताम् महोल्कामिवाकाशे दीप्यमानाम् स्वतेजसा जहाराकाशमाविश्य सीताम् वैश्रवणानुजः तस्यास्तान्यग्निवर्णानि भूषणानि महीतले सघोषान्यवशीर्यन्त क्षीणास्तारा इवाम्बरात् तस्यास्तनान्तराद्भ्रष्टो हारस्ताराधिपद्युतिः वैदेह्यानि पतन् भाति गङ्गेव गगनच्युता उत्पातवाताभिरता नानाद्विजगणायुताः माभैरिति विधूताग्राव्याजह्रुरिव पादपाः नलिन्योध्वस्तकमलास्त्रस्तमीनजलेचराः सखीमिव गतोत्साहाम् शोचन्तीव स्म मैथिलीम् समन्तादभिसम्पत्य सिंहव्याघ्रमृगद्विजाः अन्वधावंस्तदारोषात् सीताच्छायानुगामिनः जलप्रपातास्रमुखाः शृङ्गैरुच्छ्रितबाहुभिः सीतायाम् ह्रियमाणायाम् विक्रोशन्तीव पर्वताः ह्रियमाणाम् तु वैदेहीम् दृष्ट्वा दीनो दिवाकरः प्रविध्वस्तप्रभः श्रीमानासीत् पाण्डुरमण्डलः नास्ति धर्मः कुतः सत्यम् नार्जवम् नानृशंसता यत्र रामस्य वैदेहीम् सीताम् हरति रावणः इति भूतानि सर्वाणि गणशः पर्यदेवयन् वित्रस्तकादीनमुखारुरुदुर्मृगपोतकाः उद्वीक्ष्योद्वीक्ष्य नयनैर्भयादिव विलक्षणैः सुप्रवेपितगात्राश्च बभूवुर्वनदेवताः विक्रोशन्तीम् दृढम् सीताम् दृष्ट्वा दुःखम् तथा गताम् ताम् तु लक्ष्मणरामेति क्रोशन्तीम् मधुरस्वराम् अवेक्षमाणाम् बहुशो वैदेहीम् धरणीतलम् सतामाकुलकेशान्ताम् विप्रमृष्टविशेषकाम् जहारात्मविनाशाय दशग्रीवो मनस्विनीम् ततस्तु सा चारुदतीषु च स्मिता विना कृता बन्धुजनेन मैथिली अपश्यति राघवलक्ष्मणाबुभौ विवर्णवक्त्राभयभारपीडिता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 52 सर्गः।